आरम्भं करोतु। ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं वयं ह्यः चतुर्नवतितमकारिकापर्यन्तं वयं ह्यः दृष्टवन्तः। चतुर्नवतिकारिका अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः उपलब्धो निमित्तत्वं त्वयाति प्रकाशवत् इति कारिका अस्ति। तत्र जातिस्फोटविषये व्यक्तिस्फोटविषये श्लोककारिकाद्वयं तत्र अस्ति इति मया पूर्वमुक्तं। जातिस्फोटविषय विवरणं चतुर्नवतिकारिकायाः विवरणेन जातम्। नेटवर्क समस्या अस्ति मम। तर्हि अग्रिमा कारिका 95 तत्र विषयः मया पूर्वं प्रतिपादितः विषयः। इदानीं वयं कारिकां पश्यामः। 95 मध्ये तत्र विषयस्य उपस्थापनं करिष्यामि, तदनन्तरम् अग्रे वयं वाचनं कुर्मः। वयं पूर्वम् उक्तवन्तः नित्यः शब्दः ध्वनिना अभिव्यक्तः भवति। ये अभिव्यक्ताः भवन्ति, एकनिमेषः, एतदेव अस्ति खलु कारिका, एतत् 94 न, अच्छा 94 करणीयं, सत्यं न? 94 न जातमिति मन्ये। आम्। ध्वनिः न श्रूयते कस्यापि। अहं पश्यामि 93 पर्यन्तं ह्यः जातं, 94 इदानीम् अस्माभिः करणीयमस्ति। आम्। सत्यं, सत्यं, रैट् रैट् रैट्। एकनिमेषः।
अस्तु, इदानीं श्रूयते वा? मम ध्वनिः श्रूयते? हरि ओम्। श्रूयते श्रूयते। श्रूयते। इदानीं मम अद्य न जानामि, अत्र काचित् एतस्य नेट्वर्क् समस्या दृश्यते, परन्तु प्रयत्नं करिष्यामि। अस्तु, तर्हि अखण्डशब्दगतजाति जातिस्फोटवादिनां मतम् उपस्थापयति। तद् पूर्वं एतत् जातिस्फोटवादिनाम् अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृता कश्चित् व्यक्तय एवास्य ध्वनित्वेन प्रकल्पिता इति कारिका उक्ता। तदनन्तरं घटपदरूप घटपदः पटपतः इत्यादि पदानाम् उच्चारणं भवति, तेन तद् व्यञ्जकध्वनिः भवति। घट पट इत्यादि व्यञ्जकध्वनिः भवति। व्यञ्जकध्वनिना घटजातिं बोधयति इति ह्यः वयम् उक्तवन्तः जातिस्फोटवादिनां मते। व्यञ्जकध्वनिना घटजातिः बोधयति इति पूर्वं यथा गतकारिकायाम् अस्माभिः चर्चितः विषयः। तर्हि घटपदरूपेण व्यञ्जकध्वनिना घटजातिः न बुध्यते, एकं नित्यं शब्दतत्त्वं तस्यैव बोधः भवति इति सैद्धान्तिकं मतम् एतया कारिकया आचार्यः उपस्थापयति। सैद्धान्तिकं मतम् एतदस्ति। अस्मिन् मते आचार्यः किम् उपस्थापयति? एकं तथा नित्यं शब्दतत्त्वं तस्यैव बोधः व्यञ्जकध्वनिना भवति, न तु जाति। नित्यं शब्दतत्त्वम् अवबुध्यते, अभिव्यक्तं भवति, न तु जाति इति सिद्धान्तपक्षम् आचार्यः उपस्थापयति अस्मिन् श्लोके। तर्हि स्पष्टमस्ति, अस्य श्लोकस्य आशयः सैद्धान्तिकतत्त्वावतारणमस्ति। किं सैद्धान्तिकं तत्त्वम् अवतारयति? घटपदरूपेण व्यञ्जकध्वनिना अथवा व्यञ्जकध्वनिना एकं नित्यं शब्दतत्त्वम् अभिव्यक्तं भवति, न तु घटजातित्वं, घटादिजातित्वम् इति आचार्यः अनया कारिकया उपस्थापयति। कारिकां पठामः। सिद्धान्तिनां मतमस्ति, सिद्धान्तमतमस्ति एतत्। कारिकां पठित्वा अग्रे गच्छामः। अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत्। पुनरेकवारं पठामः। अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत्। इति अस्ति। उपलब्धौ निमित्तत्वम्। अस्तु,
तत्र विषयः एवमस्ति, पदच्छेदं पश्यामः। अविकारस्य अरे कस्य ध्वनिः आयाति? अविकारस्य शब्दस्य निमित्तैः विकृतः ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत् इति पदच्छेदः। अविकारस्य शब्दस्य निमित्तैः विकृतः ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत् इति तत्र पदच्छेदः। तत्र एवमस्ति, प्रकाशवत् इति अस्ति। प्रकाशवत् इत्युक्ते कस्यचित् दीपस्य प्रकाशः। दीपस्य प्रकाशे घटपटादिकं तु नास्ति। दीपस्य प्रकाशः घटपटादीनां ज्ञानस्य कारणं भवति। अंधकारे घटपटादयः भवन्ति चेत् दीपस्य प्रकाशेन किं भवति? घटपटादीनां दर्शनं भवति, ज्ञानं भवति। इत्युक्ते दीपस्य प्रकाशः घटपटादीनां भागः तु नास्ति, केवलं तस्य ज्ञानस्य कारणं भवति। तदेव मनसि निधाय आचार्यः अत्र प्रकाशवत्, प्रकाश इव इत्यर्थे प्रकाशवत् इति प्रयोगं कृतवान्। घटपटादीनां विषये इति अस्माभिः योजनीयं। तत्र घटपटादीनां विषये, कारण प्रकाशवत् इति कुत्र प्रकाशवत्? घटपटादीनां विषये तत्र ब्राकेट् मध्ये करणीयं भवति, अंशे तत् स्थापनीयं भवति। घटपटादीनां विषये प्रकाशवत् वायोः निमित्तैः, वायोः इति अत्र नास्ति, वायोः इति अस्माभिः योजनीयं। वायोः तर्हि प्रकाशवत् घटपटादीनां विषये प्रकाशवत् वायोः निमित्तैः, निमित्तैः निमित्तं भिन्न भिन्न निमित्तम् अस्ति ध्वनेः उच्चारणाय। ध्वनेः उच्चारणाय भिन्न भिन्न निमित्तानि भवन्ति। कानि निमित्तानि? वायु तत्र निमित्तं भवति। वायोः अभिघातेन ध्वनिः उत्पद्यते। वायुः ध्वनेः प्रकाशः कथं भवति? नित्य आंतरिक शब्दस्य उपलब्धौ ध्वनेः प्रकाशः कारणं भवति। यथा घटपटादीनां ज्ञाने दीपस्य प्रकाशः कारणं भवति इव शब्दस्य आन्तरिकस्य शब्दस्य प्रकाशने ध्वनेः प्रकाशः कारणं भवति इत्यर्थः। तत्र कथमस्ति? केन कारणेन तद् भवति? ध्वनेः परिपाकः कदा भवति? ध्वनेः परिपाकः अन्तः स्थितः वायुः कंठ ताल्वादि स्थानेषु तस्य अभिघातः भवति। वयं पाणिनीय शिक्षायाम् एतत् पठितवन्तः। तत्र एवमस्ति, पाणिनीय शिक्षायाम् अस्ति कथं शब्दस्य उच्चारणं भवति इति तत्र उक्तम्। तत्र वायोः अभिसङ्घातः भवति। वायुः उपरि आगच्छति, तदनन्तरं कण्ठताल्वादि स्थाने तस्य अभिघातः भवति। अभिघातेन ध्वनेः तत्र परिपाकः भवति। परिपाकः भूत्वा ध्वनेः परिपाकः भवति इत्युक्ते यत्र कण्ठे स्पर्शः भवति केषाञ्चन वर्णानां
केषाञ्चन वर्णानां तालु मध्ये स्पर्शः भवति, केषाञ्चन वर्णानां मूर्धनि भवति। एवं यत्र यत्र अपेक्षितमस्ति तत्र तत्र अभिघातः भवति। अभिघातेन ध्वनेः परिपाकः भवति। स परिपक्वः ध्वनिः बहिरायाति। तर्हि एवं तस्य क्रमः एवं भवति। यदा घटपटादीनां ज्ञाने दीपस्य प्रकाशः कारणं भवति, तद्वत् शब्दस्य प्रकाशे, शब्दस्य ज्ञाने, आन्तरिकस्य शब्दस्य ज्ञाने कण्ठताल्वादिस्थाने अभिघातः ध्वनिः, ततः उत्पन्नः ध्वनिः, परिपक्वः ध्वनिः कारणं भवति इत्यर्थः। इति तस्य आशयः। तर्हि एतदेव उक्तं, घटपटादीनां प्रकाशवत् वायोः निमित्तैः विकृतः ध्वनिः, अर्थात् निमित्तैः विकृतः ध्वनिः, भिन्नैः निमित्तैः, अर्थात् वायोः कण्ठताल्वादि तदेव निमित्तं। निमित्तं नाम अभिघातरूपेण, अभिघातरूपैः निमित्तैः विकृतः ध्वनिः विकृतः भवति। ध्वनेः विकारः अस्ति, शब्दस्य विकारः नास्ति। तस्मादेव तत्र एवम् उक्तं, शब्दस्य इत्यस्य किं तत्र विशेषणं दत्तमस्ति, अविकारस्य शब्दस्य इति विशेषणं दत्तमस्ति। अविकारस्य शब्दस्य इति अर्थात् ध्वनि विकृतमस्ति, कारण कण्ठताल्वादि स्थाने अभिघातरूपेण विकृतध्वनिः अस्ति। तस्मात् विकारः अस्ति तस्य, शब्दस्य तु विकारः नास्ति। तस्मात् अविकारस्य शब्दस्य इति प्रयोगः आन्तरिक स्वच्छन्द शब्दस्य इत्यर्थः। कारण तत्र सः शब्दः पूर्वमपि आसीत्, तस्य केवलम् उपलब्धौ अविकारस्य शब्दस्य सः विकृतध्वनिः उपलब्धौ निमित्तत्वम् उपयाति। उपलब्धौ नाम अभिव्यक्तौ अथवा बोधे कारणरूपत्वम् उपयाति, प्राप्नोति इत्यर्थः। ध्वनिः निमित्तत्वम् उपयाति, अर्थात् ध्वनि केवलं निमित्तं भवति। कस्य निमित्तं भवति? उपलब्धौ निमित्तं भवति। कस्य उपलब्धौ निमित्तं भवति? शब्दस्य उपलब्धौ निमित्तं भवति वैकृतध्वनिः। कीदृशस्य शब्दस्य? अविकारस्य शब्दस्य। तर्हि अविकारस्य शब्दस्य उपलब्धौ निमित्तत्वम् उपयाति, निमित्तत्वं प्राप्नोति इत्यर्थः। तत्र एवमस्ति, पश्यतु, तत्र किञ्चित् विवरणं करणीयं भवति। ध्वनेः विकारः इति उक्तम्, अर्थात् ध्वनेः विकृतध्वनिः, निमित्तैः विकृतध्वनिः इति उक्तम्। ध्वनेः विकारः नाम ध्वनेः उत्पत्ति। तत्र वयम् एतत् जानीमः, दीपस्य प्रकाशेन घटस्य ज्ञानं भवति। परन्तु अत्र एकः विषयः चिन्तनीयः अस्ति। दीपस्य प्रकाशात् पूर्वमपि घटः तु तत्र आसीत्। दीपस्य प्रकाशेन घटः उत्पन्नः नास्ति। एवमेव शब्दः पूर्वमपि अस्ति। ध्वनेः कारणेन, ध्वनेः निमित्तत्वेन शब्दः अभिव्यक्तः भवति। इत्युक्ते शब्दस्य अभिव्यक्तेः पूर्वमपि, अर्थात् ध्वनेः उत्पत्तेः पूर्वमपि
शब्दः तु आसीत्, शब्दस्य कापि समस्या नासीत्, शब्दः तु आसीत् एव। तत्र तथा तेन कारणेन तत् किं वक्तव्यम्, अर्थात् अन्तरिवर्तमानः अथवा अन्तरिवर्तमानं शब्दतत्त्वम् एव विकृतेन ध्वनिना अभिव्यक्तम् अभवत् इति तस्य आशयः। अन्तरिवर्तमानं शब्दतत्त्वं विकृतेन ध्वनिना अभिव्यक्तं भवति इत्यर्थः, इति तस्य आशयः। अर्थात् पूर्वमस्ति, शब्दतत्त्वं तु पूर्वमेव अस्ति, तत् केवलं ध्वनिपरिपाकेन, ध्वनिपरिपाकः नाम ध्वनेः उत्पत्तिः, ध्वनि उत्पत्तिद्वारा तत्र प्रकाशितः भवति, शब्दः अभिव्यक्तः भवति इति सिद्धान्तमतम् आचार्यः अनया कारिकया उपस्थापितवान्। तावदेव अस्मिन् विषये वक्तव्यमस्ति। अविकारस्य घटादीनां प्रकाशवत्, पुनरेकवारम् अन्वयं वदामि, घटपटादीनां प्रकाशवत् वायोः निमित्तैः विकृतः ध्वनिः अविकारस्य शब्दस्य उपलब्धौ निमित्तत्वम् उपयाति। अविकारस्य शब्दस्य उपलब्धौ निमित्तत्वम् उपयाति इति तत्र कारिकायाः अन्वयः। तत्र एतावदेव अस्मिन् विषये वक्तव्यमस्ति। वयम् अग्रे गच्छामः, तावदेव तत्र एतस्मिन् विषये विवरणम् आवश्यकम् इति मन्ये। अग्रिम एतां कारिकाम् एकवारं पठित्वा अग्रे गच्छामः। पठामः। अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत्। एवमस्ति। तर्हि इदानीम् एतत् सिद्धान्तमतम् उपस्थाप्य इदानीम् अस्माकं विषयः अग्रे गच्छति। तत्र अग्रिमः विषयः अस्ति, अहं ह्यः उक्तवान्, इदानीं 95 कारिकातः आरभ्य 100 एकाधिक 100 101 95 तः आरभ्य 6 कारिकाः 7 कारिकाः एकाधिक 100 पर्यन्तं ध्वनिकालः स्फोटे इति विषयः। ध्वनिकालः स्फोटे अर्थात् स्फोटस्य ध्वनेः च व्यङ्ग्यव्यञ्जकभावः, ध्वनिस्फोटयोः समानदेशत्वं, व्यञ्जकगतम् अनित्यत्वं व्यङ्ग्ये नास्ति। अर्थात् ध्वनिस्फोटयोः समानदेशत्वं, व्यञ्जकगतम् अनित्यत्वम्, अर्थात् व्यञ्जको नाम ध्वनिः, तस्य तु अनित्यमस्ति, तस्य अनित्यत्वं व्यङ्ग्ये नास्ति। व्यङ्ग्यो नाम शब्दः, व्यञ्जको नाम ध्वनिः, अर्थात् व्यञ्जकस्य अनित्यत्वं व्यङ्ग्ये नास्ति इति। एते विषयाः अग्रिमकारिकासु चर्चिताः। ध्वनिकालः स्फोटे इति विषयः 95 तः 100 पर्यन्तं कारिकाः।
तत्र इदानीं प्रथमकारिकायाः अवतारिकां वदामि। तत्र एवमस्ति, नित्यः शब्दः ध्वनिना अभिव्यक्तः भवति इति वयं पूर्वकारिकायाम् उक्तवन्तः। नित्यः शब्दः ध्वनिना अभिव्यक्तः भवति। लोके एवं दृश्यते, ये अभिव्यक्ताः भवन्ति ते अनित्याः भवन्ति। ये अभिव्यक्ताः भवन्ति ते अनित्याः भवन्ति लोके। उदाहरणाय तत्र अस्माभिरेव एकम् उदाहरणं स्वीकृतम्। प्रकाशेन, दीपस्य प्रकाशेन घटः अभिव्यक्तः भवति इति। तर्हि तत्र यः घटः अभिव्यक्तः भवति सः घटः नश्यति च, तत्तु नित्यं नास्ति। तस्मात् पक्वः ध्वनिः, परिपक्वः ध्वनिः तेन ध्वनिना अभिव्यक्तः शब्दः अपि अनित्यः भवितुमर्हति इति आशंकां मनसि निधाय, अर्थात् आचार्यस्य मतमस्ति अभिव्यक्तः घटः दीपस्य प्रकाशेन यः अभिव्यक्तः घटः तत्तु नित्यं नास्ति। अर्थात् लोके यद् यद् अभिव्यक्तं भवति तत्सर्वं नित्यम् इति तु नास्ति। तेन कारणेन अनित्येन ध्वनिना अभिव्यक्तः शब्दः अपि अनित्यः भवितुमर्हति इति आशंकां मनसि निधाय तस्य समाधानं कथयति अग्रिमा कारिकां पठामः, तदनन्तरं तस्य विवरणं प्रति गच्छामः। न चानित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते। न चानित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते। एवमस्ति तस्य पदच्छेदः। न च अनित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता आश्रयैः अपि नित्यानां जातीनां व्यक्तिरिष्यते इति अस्ति। न च अनित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते इति पदच्छेदः। तत्र अन्वयक्रमं पश्यामः। तत्र एवमस्ति, नित्यानां जातीनाम् इति आरम्भः। नित्यानां जातीनां, जाति तु सर्वदा नित्यमस्ति। यदा उदाहरणाय गोत्वं, घटत्वम् इत्यादि नित्याः जातयः। तादृशीनां नित्यानां जातीनां
गोत्वं घटत्वम् इत्यादीनां जातीनाम् आश्रयः भवति व्यक्ति, घटः पटः इत्यादि व्यक्ति, जात्य आश्रयः भवति सः, जातीनाम् आश्रयः अस्ति घटः पटः इत्यादि व्यक्ति। तर्हि तैः आश्रयैः नित्यानां जातीनां घटपटादीनां जातीनाम् आश्रयैः, आश्रयैः नाम किं नाम आश्रयैः तत्र उक्तं, तत्र अस्माभिः योजनीयं भवति घटपटादि व्यक्तिभिः इति योजनीयं भवति। घटपटादि व्यक्तिभिः आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः इति अत्र योजनीयम्। नित्यानां जातीनाम् आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः इति तत्र अन्वये योजनीयम् अस्माभिः अध्याहारः करणीयः। आश्रयैः व्यक्तिः इष्यते, व्यक्तिः इष्यते अर्थात् नित्यानां जातीनाम् आश्रयैः घटपटादिभिः व्यक्तिः इष्यते। व्यक्तिः इष्यते इत्युक्ते तत्र किम् इष्यते इत्यर्थः? व्यक्तिः इष्यते इत्युक्ते प्रकाशनम् इष्यते इत्यर्थः। प्रकाशनम् इष्यते, अभिव्यक्तिः इष्यते इत्यर्थः। नित्यानां जातीनाम् आश्रयैः तत्र किम् इष्यते? प्रकाशनम्। व्यक्तिः इष्यते, व्यक्तिः नाम अभिव्यक्तिः। आश्रयैः इत्युक्ते जातीनाम् आश्रयैः घटादिभिः नित्यानां जातीनाम् अभिव्यक्तिः इष्यते इति तत्र तस्य अन्वयः। अहं पश्यामि किञ्चित् भिन्नं तत्र आश्रयैः इत्यपि आरब्धुं शक्यते। आश्रयैः इत्युक्ते नित्यानां जातीनाम् आश्रयैः इति तत्र अस्तु। नित्यानां जातीनाम् आश्रयैः तत्र किं भवति? आश्रयैः इति आरम्भं कुर्मः। आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः नित्यानां जातीनाम् अभिव्यक्तिः इष्यते, तथा अन्वयं कुर्मः वयम्। आश्रयैः इति आरम्भं कुर्मः। आश्रयैः इत्युक्ते जातीनाम् आश्रयैः घटपटादि व्यक्तिभिः नित्यानां जातीनाम् अभिव्यक्तिः इष्यते, क्रियते इत्यर्थः। पश्यतु तत्र ध्वनि तत्र वस्तुतः यस्य अभिव्यक्तिः भवति तत्तु जाति अस्ति, तस्य तु किं नास्ति, तस्य नाशः न भवति, तत्तु नित्यम् अस्ति। तर्हि तेन कारणेन पूर्वोक्तदोषः अत्र न भवति। कथं? कारणम् आचार्यः स्पष्टं कथयति, आश्रयैः, आश्रयैः नाम घटपटादि व्यक्तिभिः नित्यानां जातीनां व्यक्तिः इष्यते, नित्यानां जातीनां व्यक्तिः अभिव्यक्तिः इष्यते। तस्मात् अतः, अतः इति तत्र नास्ति, अतः इति अस्माभिः योजनीयम्। अतः अनित्येषु, अनित्येषु परम् अभिव्यक्तिः इति नियमेन व्यवस्थिता च न इति उक्तम्। इत्युक्ते तस्य विवरणं कुर्मः। अतः अर्थात् कुतः? आश्रयैः घटपटादि व्यक्तिभिः नित्यानां जातीनां व्यक्तिः इष्यते, अभिव्यक्तिः इष्यते। अतः अर्थात् कस्य अभिव्यक्तिः भवति? नित्यानां जातीनाम् अभिव्यक्तिः भवति। अतः अनित्येषु, अतः अनित्येषु, अनित्येषु, अनित्येषु इत्युक्ते घटपटादिषु व्यक्तिषु अभिव्यक्तिः इति तत्र नियमेन व्यवस्थिता च न। इत्युक्ते तत्र तादृशी कापि व्यवस्था नास्ति,
केवलं व्यक्तीनामेव प्रकाशः भवति तत्र इति नास्ति। अनित्येषु तद् नित्यं नास्ति। घटपटादि व्यक्ति नित्यं नास्ति, तस्यैव अभिव्यक्ति भवति इति, व्यक्तीनामेव अभिव्यक्ति भवति इति तत्र नियमेन व्यवस्थिता च न। नियमेन व्यवस्थिता च न इत्युक्ते तत्र अनित्यमेव तत्र अभिव्यङ्ग्यम् इति तत्र नियमः नास्ति। तत्र नित्यमपि घटत्वपटत्वादीनामपि अभिव्यक्ति भवति, न तु केवलम् अनित्यस्य घटपटादि व्यक्तीनां भवति इति। किञ्चित् विवरणं करिष्यामि। अनित्याः घटपटादयः प्रकाशेन अभिव्यक्ताः भवन्ति, परन्तु अनित्यानामेव अभिव्यक्तिः भवति इति नियमः नास्ति इति सारांशः। अभिव्यक्तानामेव अनित्यानामेव अभिव्यक्तिः भवति इति तु नियमः नास्ति। अथवा ये अभिव्यक्ताः भवन्ति ते सर्वे अनित्याः इत्यपि नियमः नास्ति। उभयतापि चिन्तनीयम्। ये अभिव्यक्ताः भवन्ति ते सर्वे अनित्याः भवन्ति इत्यपि नियमः नास्ति। अनित्यानामेव अभिव्यक्तिः भवति इत्यपि नियमः नास्ति। इत्युक्ते अनित्यानामपि अभिव्यक्तिः भवितुमर्हति, नित्यानामपि अभिव्यक्तिः भवितुमर्हति। अनन्तरं ये अभिव्यक्ताः भवन्ति ते नित्याः अपि भवितुमर्हन्ति, ते अनित्याः अपि भवितुमर्हन्ति। एवमस्ति। तर्हि तत्र पश्यतु, घटत्वं, घटव्यक्ति, घटत्वम् इत्यादि जाति नित्यमस्ति। तत् जातिरपि व्यक्तिम् आश्रित्य तिष्ठति। घटव्यक्तौ घटजाति तु अस्ति एव, तत्र जाति अपि तमाश्रित्यैव भवति। तर्हि नित्यस्य जातेः अभिव्यक्ति अनित्यस्य अनित्येन व्यक्त्या भवितुमर्हति। व्यक्ति कदाचित् अनित्यं भवति, परन्तु व्यक्ति अनित्यमस्ति चेदपि नित्यस्य जातेः अभिव्यक्तिः तेन द्वारा भवति। तस्मात् अभिव्यक्ति नाम यत् पूर्वं न दृश्यते, न उपलब्धमस्ति, तस्य केवलं प्रकाशनमेव अस्ति अभिव्यक्ति। पूर्वम् अनुद्घाटितस्य, पूर्वम् अप्रकाशितस्य, पूर्वम् अनभिव्यक्तस्य कस्यचित् प्रकाशनमेव वस्तुतः अभिव्यक्ति। केवलं अभिव्यक्तिरिति प्रकाशनमित्यर्थः। तेन पूर्वं यत् अस्ति तस्यैव अभिव्यक्तिः भवति। तस्मादेव अभिव्यक्ति इति वयम् उक्तवन्तः। अन्यथा उत्पत्ति भवति। पूर्वं नासीत्। यदा दीपः, दीपस्य प्रकाशे घटः अभिव्यक्तः भवति इति वयं वदामः। दीपस्य प्रकाशे घटः उत्पन्नः नास्ति। दीपस्य प्रकाशे घटः अभिव्यक्तः। अभिव्यक्तिशब्दस्य प्रयोगः बुद्ध्या कृतः। किमर्थं? तत् पूर्वमस्ति। तत्र पूर्वमस्ति इति कृत्वा अभिव्यक्तः भवति। पूर्वं यद् नास्ति तद् दीपस्य प्रकाशेन न भवति। यदि भवति चेत् अभिव्यक्तशब्दस्य प्रयोगः न भवति, तत्र उत्पन्नः इति शब्दस्य प्रयोगः भवति। तस्मात् वयं तु उत्पत्तिपक्षं न स्वीकृतवन्तः। वयम् उत्पत्तिपक्षं न स्वीकृत्य अभिव्यक्तिपक्षं स्वीकुर्मः। अभिव्यक्तिपक्षस्य स्वीकरणेन स्पष्टता अस्ति। किमस्ति? अभिव्यक्तौ स्पष्टता एषा अस्ति, पूर्वं यदस्ति तस्यैव प्रकाशनं भवति। अनन्तरं तत्र अभिव्यक्तौ व्यक्ति भवति चेदपि तस्य आश्रयणेन, तस्य आश्रयैः जातेः अपि तत्र भवति।
जातेः स्वीकारः भवति। अनन्तरं स्पष्टं किं स्पष्टमुक्तं यद्यद् अभिव्यक्तं भवति तत् सर्वम् अनित्यम् इत्यपि नास्ति, अनित्यस्यैव अभिव्यक्तिः भवति इत्यपि नास्ति, तदा कापि व्यवस्था कुत्रापि नास्ति इति। तदेव अनित्येषु अभिव्यक्ति इति नियमेन व्यवस्थिता च न। स्पष्टम्। अनित्यादि घटादीनामेव प्रकाशनं भवति, अभिव्यक्तिः भवति इति कुत्रापि नियमिता व्यवस्था नास्ति इत्यर्थः। अर्थात् नित्यस्यापि अभिव्यक्तिः भवितुमर्हति, अनित्यस्यापि अभिव्यक्तिः भवितुमर्हति। अभिव्यक्तौ नित्यमपि भवितुमर्हति, अभिव्यक्तौ अनित्यमपि भवितुमर्हति इति भवन्तः एतद् वक्तुं न शक्नुवन्ति। यत्र दीपस्य प्रकाशेन घटः अभिव्यक्तः भवति, सः घटः वस्तुतः नित्यं नास्ति इति तद् सः वादः न तिष्ठति। घटः व्यक्तिः अस्ति, घटः न तिष्ठेत्, घटः अनित्यः भवति, परन्तु घटत्वम् इति दृश्यते तत्तु तिष्ठत्येव। सा जातिः तिष्ठत्येव, तस्य नाशः न भवति इति आचार्यस्य अत्र मतं। तेन नित्यता वा अनित्यता वा एकैकस्य वस्तुनः स्वभावः। अभिव्यक्तः घटः अनित्यम् इति कथयति, तद् अभिव्यक्तम् अभवत् इति कारणेन न, अभिव्यक्तम् अभवत् इति कारणेन न, तेन सह कोऽपि सम्बन्धः नास्ति तस्य। अभिव्यक्तपदार्थः नित्यम् इति वदति, तदपि अभिव्यक्तं भवति इति कारणेन न। वस्तुतः अभिव्यक्ति इति केवलम् अनित्येन सह सम्बन्धः अस्ति इति कापि क्लिप्तता नास्ति, कुत्रचित् क्लिप्तता नास्ति, इत्युक्ते तथा नियमता नास्ति इति कथनस्य आशयः। अभिव्यक्तः यत्किमपि भवति अभिव्यक्तं तत्सर्वम् अनित्यमिति कुत्रापि नियमेन व्यवस्थितं नास्ति इति आचार्यस्य मतं। तावदेव एतस्याः कारिकायाः विषये वक्तव्यमस्ति। अन्वयं पश्यामः। नित्यानां जातीनाम् इति आरम्भं कर्तुं शक्यते, अथवा इतोपि सरलतायै कथम् एवमपि कर्तुं शक्यते। आश्रयैः घटपटादिव्यक्तिभिः नित्यानां जातीनां व्यक्तिः इष्यते। अतः अनित्येषु परम् इति योजनीयम्। अतः अनित्येषु परम् अभिव्यक्तिः इति नियमेन व्यवस्थिता भवति, व्यवस्थिता च, नियमेन व्यवस्थिता च न भवति इति तस्य आशयः। एतावदुक्त्वा पठित्वा अग्रे गच्छामः। पठामि। न चानित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते। एवमस्ति। इदानीम् अग्रिमा कारिका। शब्दः व्यङ्ग्यः, ध्वनिः व्यञ्जकः इति अस्माकं विषयः पूर्वमुक्तः। शब्दः ध्वनिः तयोः सम्बन्धः व्यङ्ग्यव्यञ्जकसम्बन्धः।
व्यङ्ग्यव्यञ्जकभावः। व्यङ्ग्यव्यञ्जकभावानां व्यङ्ग्यव्यञ्जकानां समानदेशत्वम् आवश्यकम्। कथम् इति यदा उदाहरणाय एकः दीपः, सः दीपः तस्मिन् देशे यः वस्तुविशेषः भवति तस्य प्रकाशनं करोति। मम गृहस्य अन्तः यः दीपः भवति सः तु अपरस्य पार्श्वगृहस्य अन्तः यः वस्तुविशेषः भवति तस्य प्रकाशनं तत्र एवमस्ति। विषयः एवमस्ति, ध्वनेः स्फोटस्य च समानदेशत्वं नास्ति। ध्वनिः अन्यत्र तिष्ठति, स्फोटः अन्यत्र भवति। ध्वनि कण्ठताल्वादिषु भवति। ध्वनेः उत्पत्तिः कुत्र भवति? कण्ठताल्वादिषु भवति। स्फोटः तु आन्तरिकः अस्ति। तेन कारणेन व्यङ्ग्यस्य आन्तरिकस्य शब्दस्य व्यञ्जकस्य कण्ठताल्वादिस्थानवर्तिनः ध्वनेः च समानदेशत्वं नास्ति। समानदेशत्वं नास्ति चेत् ध्वनि स्फोटस्य व्यञ्जकः भवितुं न अर्हति इति आक्षेपः। तस्य आक्षेपस्य समाधानं करोति एषा कारिका, 96तमा कारिका। कारिकां पठामि। देशादिभिश्च सम्बन्धो देशादिभिश्च सम्बन्धो दृष्टकायवतामिह दृष्टकायवतामिह देशभेदविकल्पेऽपि देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः न भेदो ध्वनिशब्दयोः। पुनरेकवारं। देशादिभिश्च सम्बन्धो देशादिभिश्च सम्बन्धो दृष्टकायवतामिह दृष्टकायवतामिह देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः ध्वनि शब्द अस्ति वा स्फोट अस्ति मध्ये? देशादिभिः च सम्बन्धः दृष्टः कायवताम् इह देशभेदविकल्पे अपि न भेदः ध्वनिस्फोटयोः इति पदच्छेदः। देशादिभिश्च सम्बन्धः दृष्टः कायवताम् इह देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः इति पदच्छेदः। इह कायवताम् इह। इह इत्युक्ते लोके। इह इत्युक्ते लोके। कायवताम्। कायवताम् इत्युक्ते मूर्तशरीरिणां, यस्य शरीरं मूर्तशरीरिणः सन्ति तेषां कायवतां परं देशादिभिः सम्बन्धः दृष्टः। यस्य यस्य मूर्तशरीरता अस्ति, अर्थात् पदार्थरूपेण, यदा घटः वा पटः वा इत्यादि इत्यादि सर्वं मूर्तशरीरिणः, तेषां देशादिभिः सम्बन्धः दृष्टः।
तस्य सम्बन्धः भवति देशादिभिः सह। ध्वनिः शब्दयोः विषये, विषये इति अस्माभिः योजनीयः। ध्वनिशब्दयोः विषये अर्थात् ध्वनेः तथा शब्दस्य च विषये देशभेदविकल्पेऽपि, ते भिन्न भिन्न देशे सन्ति इति भासते चेदपि देशभेदविकल्पेऽपि, देशभेदविकल्पेऽपि इत्युक्ते भिन्न भिन्न देशः इति, ध्वनेः देशः भिन्नः, शब्दस्य देशः भिन्नः इति भासते चेदपि सः न वास्तविकः भेदः, सः भेदः वास्तविकः न इति आचार्यः अत्र कथयति। मूर्तम् इत्युक्ते किमस्ति? मूर्तम् इत्युक्ते यस्य केन केनापि प्रकारेण परिमाणः भवति, अर्थात् नियतदेशः, नियतकालः इत्यादि मूर्तवस्तूनामेव भवति, मूर्तशरीरिणामेव भवति। शब्दः तु मूर्तः नास्ति, तद् नित्यमस्ति। कारणं मूर्तमस्ति यत्किमपि तद् नित्यमिति वक्तुं वयं न शक्नुमः। शब्दः नित्यः, सः नित्यः इत्युक्ते सर्वव्यापी अपि अस्ति। तस्मात् सर्वव्यापी अपि अस्ति इति कृत्वा व्यञ्जकस्य ध्वनेः समदेशत्वं स्फोटस्य नास्ति इति यत् कथयति तद् योग्यं नास्ति। कारणं शब्दः तु सर्वव्यापी अस्ति। व्यङ्ग्यः शब्दः हृदयाकाशे भवति, व्यङ्ग्यः शब्दः हृदयाकाशे भवति, अनन्तरं सः सर्वव्यापी अस्ति। सर्वव्यापी अस्ति इति कृत्वा तेषां स्थानं, तयोः स्थानं समानमेव। एतदेव महाभाष्यकारः महाभाष्ये श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः आकाशदेशः शब्दः इति उक्तमस्ति। शब्दविषये, शब्दस्य विषये महाभाष्यकारस्य विवरणमस्ति। किं? श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः आकाशदेशः शब्दः। शब्दः, शब्दस्य देशः आकाशदेशः, स्पेस इत्युक्ते सः सर्वव्यापी अस्ति। आकाशः एकः, अनेक आकाशाः न सन्ति, आकाशः स्पेस एकः, तत्र सः देशः शब्दस्य इत्युक्ते आकाशः देशः भवति चेत् शब्दस्य एकत्वं, शब्दस्य सर्वव्यापित्वं स्पष्टं, तदेकमेव अस्ति। तर्हि तत्र कथं विवरणम्? एकम् एकं च पुनराकाशम् इति विवरणम्। एकः च पुनराकाशः, अर्थात् श्रोत्रेन्द्रे श्रोत्रोपलब्धिः इत्युक्ते श्रोत्रेन्द्रियेण तस्य प्राप्ति भवति शब्दस्य, तस्य उपलब्धि श्रोत्रेन्द्रियेण भवति। बुद्धिनिर्ग्राह्यः, बुद्ध्या ग्रहीतुं योग्यः, अवगन्तुं योग्यः इति द्वितीयः विशेषणं। द्वितीयं विशेषणं किमस्ति? प्रथमं विशेषणं श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः। प्रयोगेण, प्रयोगेण योग्येन प्रयोगेण ध्वनिना सुव्यक्तः, अर्थात् अभिज्वलितः नाम सुव्यक्तः, सुस्पष्टः इत्यर्थः। प्रयोगेण अभिज्वलितः, योग्येन प्रयोगेण सुव्यक्तः, आकाशदेशे स्थितः शब्दः इति महाभाष्यकारस्य विवरणं शब्दविषये। तर्हि तस्य देशः आकाशदेशः।
तदनन्तरम् आचार्यः वदति एकः च पुनराकाशः, सः आकाशः पुनः एकः, अर्थात् तत्र एक एव आकाशः भवति। तस्मात् स्पष्टमस्ति एषः शब्दः सर्वव्यापी, सर्वव्यापी शब्दः। तर्हि सर्वव्यापिनः शब्दस्य ध्वनिना सह समदेशत्वं भवत्येव, कारण ध्वनि तु कुत्रापि भवतु, शब्दः तु सर्वदेशः, सर्वत्र व्यापी अस्ति। तेन कारणेन तस्य समदेशत्वं नास्ति इति मतं योग्यं नास्ति। शब्दस्य व्यङ्ग्यस्य शब्दस्य व्यञ्जकस्य ध्वनेः च समदेशत्वम् अस्ति एव इति कथनस्य आशयः। तेन कारणेन पूर्वोक्त प्रकरणम् एतेषां विषयः कथमस्ति, एषः विषयः मूर्तः नास्ति। मूर्तशरीरिणां भवता उक्तं मतं योग्यं, मूर्तशरीरिणां देशेन कालेन सह सम्बन्धः भवति, घटपटादीनां तु भवति, परन्तु अमूर्तस्य विषये तथा नास्ति। शब्दः अमूर्तः, शब्दः अमूर्तः इति कृत्वा सर्वव्यापी। तर्हि सर्वव्यापिनः अमूर्तस्य शब्दस्य व्यङ्ग्यस्य ध्वनिना सह व्यञ्जकेन सह समदेशत्वम् अस्ति इति एतया कारिकया आचार्यः पूर्वोक्त आशंकां परिहरति, अथवा पूर्वोक्त आशंकायाः समाधानं यच्छति। इह लोके, इह इत्युक्ते लोके इति अस्माभिः स्वीकरणीयम्। इह लोके कायवतां परं, परम् इति अस्माभिः योजनीयम्। इह लोके कायवतां परं देशादिभिः सम्बन्धः दृष्टः। ध्वनिशब्दयोः विषये देशभेदविकल्पे अपि न वास्तविकः भेदः। तत्र वस्तुतः रूपेण तत्र देशभेदः नास्ति इति आचार्यः अनया कारिकया तस्य समाधानं करोति। कारिकां पठामः। देशादिभिश्च सम्बन्धो देशादिभिश्च सम्बन्धो दृष्टकायवतामिह कायवतामिह देशभेदविकल्पेऽपि देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः न भेदो ध्वनिशब्दयोः। एतावदेव इदानीम् अत्र वयं समापयामः। अग्रिमभागः श्वः रात्रौ पुनः वयम् उपविशामः। अस्तु, शुभरात्रि महोदय। शुभरात्रि महोदय।